श्री परमात्मने नमः अथ श्री विष्णु सहस्रनाम स्त्रोत्र यस्य स्मरण जन्म संसार बंधना विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे नमः समस्त भूतानां आदि भूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वैशम्पायणवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशा युधिष्ठिर शान्तनवं पुनरेवाभ्यभाषक युधिष्ठिरवाच किमेकं दैवतं लोके किमवाप्यकं वाभ्यकं परायणं स्तुवन्तः कं गोधर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तोर्जन्मसंसारवन्दनात् भीष्म उवाच जगत्प्रबुन्देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषसततोत्थिता तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ज्ञायनस्तुवन्दमस्य यजमानस्तमेव च अनादि निधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्कुर्नित्यं सर्वदुखातिभूभवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं अद्भुतं सर्वभूतभवद्भवं ईशमे सर्वधर्मनाम धर्मोधिकतमो मतः यदक्त्या पुंडरीकाक्षं सरे परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रय मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वः पिता एतस्सर्वाणि भूतानि भवन्त्यादियुगागमे यस्म्यश्च प्रणयं यान्ति पुनरेव वयवक्षये तस्य लोक प्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम संश्रम में पाप भयापहम यानि नामानि गवनानि विक्षातानि महात्मना ऋषि तानि वक्षामि भूतये ओम विश्वम विष्णु वशिटकारो भूत भव्य प्रभु प्रुद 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 भूत प्रुद्ध भूत प्रुद्धाओ भूत परमात्मा च मुक्तानां परमागति अव्यय पुरुष साक्षी शत्रुक्षर एव योगो योग विद नेता प्रधानपुरशे नारसिंह वोश्रीमकेशवपुरषोत्तम शर्वशर्विवस्थनुर्भूता दीर्निधिव शो भावनुभर्ता प्रभु प्रभुरीश्वर स्वयंभुशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश विश्वकर्मा पद्मनाभूमरप्रभुः विश्वकर्मानुस्पष्टविष्टस्थविरुध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षप्रतर्दनः प्रभुतस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशानप्राणितप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भुगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मान् सुरेशरणं शर्म ईश्वरे का प्रजाभवा संवत्सरो व्यालप्रत्ययः सर्वदर्शनः सर्वेश्वर सिद्ध सिद्धिसर्वादीरच्युता ऋषा कपिर्मे आमा सर्वयोग विस वसुर सत्य सत्मा संहित समोघ कुंडलीकाशकर्माषा रुद्रो बहुशुराभ्रूर्वो शुचिश्रवा अमृत शाश्वतस्तानुर्वरारोह महात सर्व भगत सर्व वेदो वेदविदु दंगो वेदांगो वेदविद्वकवि लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृता चतुरात्मा चतुर्युह चतुर्दंष्ट्रा चतुर्भुजः राजेश्वर भोजनो भोगता ऐष्णुर जगदादिजा अनभो विजयो जैता विश्वयो निपुर्नवसु उपेन्द्रो वामशूरमो शुचिचिता अतीन्द्र संग्रह सर्गोदृता विद्य सदागी विरहातीियो महामत्साह महाबरा महाबुद्दिर्मी महाशक्तिर्मुति महा महा अनिर्देश्य वुश्रीमे आत्मा महाद्रिध्रुक् महेश्वासु मही भर्ता श्रीनिवास सता गति अनिरुद्ध अनिधसुरानंदो गोविंदो गोविदापति मरीचित मनोहंस प्रजापति अमृत सुतपा सिंह संदाता सन्धि स्थिरा अजो दुर्मशन शस्ताश्रुता गुरगुतमो गुरु धाम सत्य पराक्रमा निमिषो निमिष वाचस्पति वाचस्पतिधारधी अग्रनिर्ग्रामनि श्रीमान्यायो नेता समीरणाः सहस्रमुर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दना असंवर्तको वन्नेरनिलोधरनिधरा सुप्रसादप्रसन्नात्मा विश्वद्रोगिविश्वभुगिभु सत्कर्ता सत्कृतः साधुर्जन्युर्नारायणो नरः असङ्ख्ययो प्रमेयात्मा विशिष्टशिष्टकृच्युचि सिद्धार्थसिद्धसंकल्पसिद्धिससिद्धिसाधनः ऋषायिऋषो रुश विष्णुरुषपर्वारुषोधरा वर्धनो वर्धमानश्च विविक्तशुद्धिसागरा सुभयो दुर्धरो वाग्मी महेन्द्रो वसुधो वसु, वसु। नैकरूप बृहद्रूप शिपिविष्णप्रकाशना ओजस्तेजो दुतिधर प्रकाशात्मा प्रतापणा ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करदिति अमृतांशुद्भोभानुश्यशुबिन्दुसुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनपावनो नः कामः कामकृत्तान्त कामकामकृदप्रभो युगादिकृतयुगावर्तो नैकमायो महाशणा अदृष्टो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेश्व शिखण्डेनः सूर्षः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अचुतप्रथितप्राणप्राणदुर्वासवानुजः अपामिधिर्धिष्ठानमप्रमर्थप्रतिष्ठितः स्कन्दस्कन्दधरोधुर्यो वरदो वायुवाहणः वासुदेवोभुवद्भानुराजिदेव पुरन्दरः अशोकस्तारणसारः शुरश्चरः अनुकुलशतावर्ता पद्मिपद्मनिभेक्षणाः पद्मा गोरविन्दाक्ष पद्मवर्भशरीरभृत् महर्विरुद्धवत्माक्षो गरुडध्वजा अतुलशर्वो भीमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मी समितिञ्जयः विक्षरोहितो मार्गो हेतुर्नामोदरसा नरो महाभागो वेगवान श्रीगर्भ उद्भवक्षुभनोदेवगर्भपरमेशर कर्ण करण कर्ता कर्ता नो व्यवसाय व्यवस्थान संस्थान करणधिपरम स्पष्ट सुष्ट रामो भीराम विरजो मगने नो नीन शक्तिमता श्रेष्ठो धर्मो धर्म वैकुण्ठपुरुषप्राणप्राणदप्रणवकृतु हिरण्यकरवशत्रुघ्नो व्याप्तो वायुरदोक्षदः ऋतुसुदर्शनकालपरमेष्टिपरिग्रहा उग्रसंसरो दक्षो विश्रामो विश्वदक्षिणा प्रमाणं विस्तानस्तावरस्थानुप्रमाणं बीजमव्यम् अर्थोनर्थमहाकोशो महाभोः महाधनः अनिर्विन्नस्तविष्टो भूर्धर्मयोः महामकः नक्षत्रणीमिनक्षत्रे क्षमक्षामसमीहनः यज्ञयजो महेजश्च क्रतुःसत्रं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुरतः सुमुखसूक्ष्म सुवोष सुखदस्रोत् मनोहरोचितक्रोधो वीरबाहुरविदारणः स्वपनस्वोषो व्यापीनैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सि रत्नगरवो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विदाता कृतलक्षणा भवस्ति देवी सत्त्वस्तसिंहो भूषमहेश्वर आदिदेवो महादेवो देवेषु देवो हृद्गुरु उत्तरो गोपतिरगोक्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपिन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमपुरूजितपुरुसत्तमः विनयोज सत्यसन्धो दाशारः सत्त्वतां पती जीवो विजयता साक्षी मुकुन्दोमीतविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तका अजो महारस्वाभावयोजितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधरमातृविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषुनः कनकाङ्गली वियोगविरोगह नो गुप्तचक्रगदाधरः वेदास्वाङ्गुजितकृष्णो दृढसंकर्ष नोचुकः वरुणो वारुणोरुक्ष पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमालिहलालुदा आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन् वा खण्डपरशुहृदारुणो द्रविनप्रदाः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिलयो निजाः त्रिसामासामगस्सामनिर्वाणं भेषज संन्यासकृच्छमश्शान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तितस्रष्टा कुमुदकुवलेशया गोहितो गोपतिरगुप्ता ऋषवाक्षो ऋषप्रिया अणिवर्तिनिवृत्तात्मा संक्षिप्ता क्षमकृच्छ श्रीवत्सवक्षा श्रीवास श्रीपतिश्रीमता मुरा श्रीध्रीश्रीनिवास श्रीमिधि श्रीविभावना श्रीधर श्रीकर श्रीधरश्रीकरश्रेय श्रीमाल्लोकत्रयाश्रया स्वक्ष्वस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरा विजितात्मा विधेयात्मा सत्कीर्तिश्चिह्नसंशया उदीर्ण सर्वतश्चक्षुरनिश शाश्वतस्थिरा भूषयो भूषणो भूतिर्विशोकशोकनाशना अर्चिष्मानर्चितः अर कुम्भो विषुदात्मा विषोधना अनिरुद्ध प्रतिरतप्रतिन्योमितविक्रमः कालनेमेनिहा वीरशौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामिकान्तकृतागमः अनिर्देश्यवपुरुविष्णुर्विनो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धना ब्रह्मविद्ब्रह्मणो ब्रह्मे ब्रह्मन्यो ब्रह्मणप्रियाः महाक्रमो महाकर्मा महातेजाघोरवा महाक्रतुर्महायज्वा महायज्ञो महाविस्तव्यस्तव प्रियस्त स्तुतिस्ोता पूर्णपूरयता पुण्यपुण्यकीर्तिरनाम मनोजवस्तीर्थको वसुरेता वसुप्रद वसुप्रदो वासुदेव वसुर्वसुमना हवि सदगति सत्कृति सत्ता सद्भूति सत्परायण शूरसेनोय दुःसृष्टसंनिवासस्वयामुना हुतावासो वासुदेवः सर्वासुनिनयो नः दर्पहा दर्पदोदृप्तो दुर्धरोधा पराजिताः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिश्शतानाः एकोनैकस्य वक्तः किम् इत्तत्पदमनुत्तमं लोकबन्धुर्लोकनातु माधवभक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्चन्दनाङ्गली वीरहाविषमश्रून्यो वृताशीरचलच्चलाः अमानिमानदोमन्यो लोकस्वामी धृलोकधृ सुमेधामेधयोधन्यसत्यमेधाधराधराः ऋषो दुतिधर सर्वशस्त्रभृतामराः प्रग्रहो निग्रहो विग्रहो नैकशृङ्गो गदाग्रजाः चतुर्मूर्तिचतुर्भावचतुर्युहच्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद चतुर्भावचतुर्वेदविदेकफ समावर्तुनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासुदुरार्यः शुभाङ्गलोकसारङ्गस्तन्तुस्तन्तुवर्धनाः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमाः उद्भवस् सुन्दरः सुन्दो रत्ननामस्सुलोचनाः अर्को वाचिसंशृङ्गजयन्तः सर्वविच्चैः सुवर्णविन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महामृतु महाकर्तु महाभूतु महानिधिः कुमदकुन्दरकुन्दः पर्जन्यः पावमोदिताः अमृतांशुमृतवपुः सर्वज्ञः सर्वतोमुखाः सुलभसूरत सिद्धशत्रुजिच्छत्रुतापनाः न्यग्रोधो दो दोमरश्वत्थश्चानुराङ्ग्रणिषुदनाः सहस्रार्चिर्सप्तजूहःसप्तैधः सप्तवाहनाः अमूर्तिरुनुगोचिन्त्यो भयकृद्भयनाशनः अनुर्भृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वस्य प्रागंशंशवर्धनः भारभृत्कथितो योगी योगिशः सर्वकामनः आश्रमश्रम नश्याम सुपर्णो वायुवानः धनुर्धरो धनुर्वेदो दण्डोदमरितादमः अपराजितः सर्वसहो नियन्तानिमो यमः सत्वान सत्य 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 धर्म पारायण अभिप्राय प्रियाहोर प्रिय प्रीतिवर्धन विहाय सगतिर्ज्योति सुचिर्भूत भुक् रविर्विलोचन सूर्य सविता विलोचन अनंतभूत भुगभोक्ता सुबुदोलोग्रजा अनीवर्ति अनिर् अनंतभूत भुगभोक्ता सुखदो नई खजो प्रजा अनिर्भिन्न सदाषि लोकाधिष्ठान सनात्सनाकन कपिलकपस्वस्तिस्वस्ति का स्वस्ति स्वस्ति, स्वस्ति दक्षिण अरौद्रकुंडली चक्री विक्रमित शासन शब्द शिशिर शर्वरिकेशो दक्ष दक्षिणक्ष विवत्तमो वीतभयुण्यश्रवन कीर्तना उत्तारणों दुष्कृति पुण्यधुस्वनाशन विरहारक्षणः सन्तौ जीवनपर्यवस्थिताः अनन्तरूपणन्तस्त्रिर्जितमन्युर्भयापः चतुरस्रोगभीरात्मा विदेशो व्यादिशो दिशाः अनादिभुर्वो लक्ष्मी सुविरोरुचिरङ्गदा जनो जनजन्मादिर्भीमो भीमपराक्रमः आधारजलयोधाता पुष्पधा सप्रजागरा ऊर्ध्वसत्पथाचारप्राणदप्रणवप्पनाः

देवकीनन्दनसृष्टाक्षितिशप्पापनाशनाः शङ्कवृन्नन्दकी चक्रीषारं धनवाघदाधरा कृथाङ्गपाणिरक्षभ्यः सर्वप्रवरनायुधः शङ्कवृन्नन्दकी चक्रीषा रं धनवाघदाधरा कृथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुगः सर्वप्रहरणायुगाः हरिः ओं इति हरिः ओं कस्मत् हरि ओं कस्मत् हरिः ओं कस्वत् पुण्डलीकवर्दा हरिविट्ट श्रीज्ञान गोपालकृष्णभगवान् की